सुप्रभातम्। आरम्भं कुर्मः वयम्। येनोक्तरसमां नायमनिगम्य महेश्वरा कृत्स्नं व्याकरणं प्रोक्तं तस्मै वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं श्रौत्रार्हन्ति जनैर्विण्णैर्महर्षिभिर्भर्गं तौष्टूयमानोऽप्यगुणो विभुर्विजयते। एकं सूत्रं दृष्टवन्तः। शिल्पिनि ष्वन् इति सूत्रं वयं पठितवन्तः। शिल्पिनि ष्वन् इति सूत्रं ह्यः पूर्णं कृतवन्तः। अद्य इदानीं वयम् इतः अग्रे गच्छामः। गास्थकन् इति अग्रिमं सूत्रमस्ति। गास्थकन् इति अस्ति अग्रिमं सूत्रम्। एकनिमेषः। तत्र एकनिमेषः अहं तत् फैल् ओपन् करोमि। एकनिमेषः। गास्थगन् इति तत्र सूत्रं। गास्थगन् इति तत्र गाः इति थगन् गस्थगन् इति अस्ति। गः थन् इति सूत्रमस्ति। द्विपदं सूत्रमस्ति। एकनिमेषः तत् किञ्चित् पेज् तत्र थकन् इति प्रत्ययविधायकं धकन् इति प्रत्ययविधायकं सूत्रमस्ति। गै इति धातुः अस्ति। गै धातोः थकन् प्रत्ययः विधीयते। तत्र पूर्वोक्तः अर्थः शिल्पिनि इति अत्र अनुवर्तते। शिल्पिनि इति अत्र अनुवर्तते। गै धातोः गः इति तत्र गायतेः थगन् स्यात् इति तत्र उक्तमस्ति। गायतेः थगन् स्यात् इति अस्ति। गायतेः थगन् स्यात् इत्युक्ते तत्र गै इति धातु। गै धातोः तत्र सूत्रार्थः एवं भवति। गै धातोः शिल्पिनि अर्थे, शिल्पी इत्यर्थे तत्र शिल्पी इत्यर्थः इत्युक्ते वयं दृष्टवन्तः क्रिया कर्म कर्मणि कौशलं तत्र अस्ति। तत् कौशलं यदा वयं शिल्पिनि ष्वन् इत्यत्र तत्र वयं तत् चर्चां कृतवन्तः। तत्र अस्तु क्षम्यताम्। इति गस्थगन् इति अस्ति। गायतेः थगन् स्यात् शिल्पिनि कर्तरि इति तत्र अस्ति। तत्र एतेषाम् अनुवृत्तिः भवति। शिल्पिनि ष्वन् इति अनन्तरं तत्र अनुवृत्तिः शिल्पिनि इति पूर्वसूत्रात् तत्र अनुवृत्तिः भवति इति अहम् उक्तवान्। तर्हि तत्र विशेषतया किमपि वक्तव्यं नास्ति। गै धातोः शिल्पिनि इत्यर्थे, शिल्पिनि अर्थे ष्वन् इति तत्र एवं थगन् इति प्रत्ययः अत्र भवति। अत्र किञ्चित् दुष्टः दत्तः अस्ति। वस्तुतः शिल्पिनि इति अनुवृत्तिः अस्ति, ष्वन् इति अनुवृत्तिः नास्ति। अत्र अपरः प्रत्ययः भवति। तत्र थगन् इति प्रत्ययः भवति। गाथकः इति रूपं भवति। गाथकः इत्युक्ते किमस्ति? गाथकः गायतीति गाथकः, गायतीति गाथकः इति अस्ति। गायतीति गाथकः इति प्रयोगः भवति। तत्र पश्यामः गै धातोः शिल्पी इत्यर्थे यदा धातुः अस्ति गै इति धातुः अस्ति।
गै इति धातुः अस्ति तत्र किं भवति इति पश्यामः। गै धातोः ऐ अस्ति खलु, ऐ अस्ति इति चेत् तत्र किं भवति, ऐ भवति चेत् गै शब्दे इति भुवादिगणपठितधातु, तत्र गै शब्दे इति धातोः गायति इति रूपं निष्पद्यते। गायति, गायतः, गायन्ति इति तत्र रूपं निष्पद्यते। तस्मात् भवति एतत् गै इति प्रक्रिया सरला प्रक्रिया। तत्र प्रक्रियार्थं किमपि विशेषतया द्रष्टव्यम् इति किमपि नास्ति। गै धातु, गै धातोः वयम् आदेश उपदेशे अशिति इति भवति। गै इति धातु, गै इति धातोः कः प्रत्ययः भवति, थकन् इति प्रत्ययः भवति। थकन् इति प्रत्ययः गै थकन् इति भवति। तर्हि आदेश उपदेशे अशिति तद् वयं जानीमः, इकारान्त धातोः आकारः आदेशः भवति। तर्हि गा इति भवति, अनन्तरं थगन् इति भवति। थगन् इति प्रत्ययः भवति। रैट्, थगन् इति प्रत्यये तत्र किम् अवशिष्यते, नकारस्य संज्ञालोपः भवति। नकारस्य संज्ञालोपः भवति चेत् थग इति अवशिष्यते, मिलित्वा गाथक इति रूपं भवति। गाथक इति रूपम् एवं भवति। गाथक इति प्रातिपदिकं भवति। गायति इति गाथकः, तस्मात् प्रातिपदिकसंज्ञा प्रथमा एकवचने सुप्रत्यये ऋत्वे विसर्गे गाथकः इति रूपं भवति। गाथकः इति भवति, गाथकः इति रूपं भवति। एतत् स्पष्टम् अभवत् इति मन्ये। तत्र केवलम् एकमेव रूपमस्ति, एकमेव सिद्धरूपमस्ति, गस्थकन् इति सूत्रम्। तत्र गाथकः इति गाथकः, गाथकौ, गाथकाः इति सिद्धरूपं भवति। तत्र एतद् अग्रे गच्छामः वयं। तत्र पुनः अग्रिमं सूत्रमस्ति न्युट् च इति अग्रिमं सूत्रं। न्युट् च इति सूत्रं पश्यतु। न्युट् च गायनः, तत्र गायनः इत्यपि रूपमस्ति तत्र कृतन्ते। गायनः इत्यपि रूपमस्ति तत्र। गायनः इति भवति तत्र न्युट् च इति न्युट् प्रत्ययः अपि भवति इत्यर्थः। कस्मात् न्युट् प्रत्ययः अपि भवति? एतस्मात् गै धातोः। तत्र पुनः शिल्पिनी इति अनुवर्तते, गः इति अनुवर्तते, अनन्तरं कृत् इति अस्ति। अत्रापि शुण् इति दृश्यते, तद् दुष्टः अस्ति। तत्र वस्तुतः गै इति गः इति अनुवर्तते। अत्र मूलपूर्वसूत्रात् तत्र शिल्पिनी शुण् इति सूत्रात् शिल्पिनी इत्यर्थः अनुवर्तते। गस्थगन् इति सूत्रात् गः इति अनुवर्तते। एवं तत्र भवति न्युट् च इति अस्ति। न्युट् च इत्युक्ते तत्र किं भवति, गायतेः न्युट् प्रत्ययः भवति शिल्पिनी कर्तरि इति अस्ति, सोऽपि भवति इति। तत्र गायतेः गै धातोः न्युट् प्रत्ययः अपि भवति, कुशलतां दर्शयति। यत्र कुशलतां दर्शयति तद् वयं जानीमः। यदा क्रियाकौशलं यत्र दर्शयति, क्रियाकौशले अर्थे शिल्पिनी कर्तरि इत्युक्ते क्रियाकौशलं यत्र दर्शयति तत्र तद् वयं ह्यः दृष्टवन्तः। गायतेः न्युट् प्रत्ययः भवति शिल्पिनी कर्तरि कर्तर्थे इति। तर्हि गायति इति गायनः इत्यपि रूपमस्ति। यदा गाथकः इव गायति इति गायनः इत्यपि रूपं भवति। तत्र कौमुद्यां तु तथा विवरणं किमपि नास्ति, केवलं गायनः इति दत्तमस्ति। टित्वाद् गायनी इति अस्ति। तत्र न्युट् इति प्रत्ययः, न्युट् प्रत्ययः टित् अस्ति। तत्र नकारः अपि इत् अस्ति, टकारः अपि इत् अस्ति। तेन कारणेन यु इति अवशिष्यते। यु इत्यस्य स्थाने युवोरनाकौ इति सूत्रेण अनादेशः भवति। अनादेशः भवति चेत् गायनः इति रूपं भवति, तद्वयं जानीमः। तत्र पश्यामः वयं तत्र किं भवति इति। नकारः टकारः इत् भवति, यु भवति, युवोरनाकौ इति तत्र मूलतः तत्र आर्धधातुकमस्ति, आर्धधातुकमस्ति इति कृत्वा पश्यामः कथं प्रक्रिया भवति इति।
तत्र एवमस्ति गै धातोः पूर्वं यथा उक्तं गै धातु तु वयं पूर्वं दृष्टवन्तः। गै धातोः ण्युट् प्रत्ययः, ण्युट् प्रत्यये नकारस्य इत्संज्ञालोपः, टकारस्य इत्संज्ञालोपः, तेन तत्र किं भवति यु इति अवशिष्यते। यु इत्युक्ते ण्युट्। तदनन्तरं किं भवति गै अनन्तरं पुनः तत्र किं भवति तत्र एवं भवति गै इति भवति। तत्र गै इत्यस्य पुनः अन इति तस्य एतद् भवति। यु इत्यस्य स्थाने युवोरनाकौ इति गै इत्यस्य आदेश उपदेशे अशिति इति सूत्रेण आकारः भवति गा अन इति भवति। गा अन इति भवति। तत्र इदानीं गा अन इति भवति गायन इति जातं गा अन। तदनन्तरं किं भवति तत्र नित् प्रत्ययः अस्ति खलु, नित् प्रत्ययः अस्ति इति कृत्वा ण्युट् अस्ति न, नित् प्रत्ययः। स्मरन्तु एकवारम् आतो युक् चिण् कृतोः इति सूत्रं। किञ्चित् किञ्चित् सूत्राणि अस्माभिः अपि स्मर्तव्यानि, रूपाणि दृष्ट्वा कथं करणीयमिति। तत्र किं भवति इदानीम् आतो युक् चिण् कृतोः इति सूत्रेण तत्र किं भवति युक्कागमः भवति। युक्कागमे य इति अवशिष्येत। युक्कागमः पूर्णं करणीयं वा आवश्यकता नास्ति इति मन्ये, भवन्तः जानन्ति युक् इति भवति। युक् भवति चेत् एवं भवति युक् अन। एकवारं स्मरतु तद्। तत्र गा इति भवति, गा अनन्तरं तर्हि एवं भवति युक्कागमस्य अनुबन्धलोपे एवं अन इति भवति। गाय अन एवं मिलित्वा गायन इति सिद्धरूपं भवति। गायन इति सिद्धरूपं भवति। एवम् अस्माकं प्रक्रिया भवति। तत्र गै अन अनन्तरं तत्र आदेशो उपदेशे अशिति इति आकारः गा अन, गा युक् आतो युक् चिण् कृतोः गा युक् अन। तदनन्तरं तत्र अनुबन्धलोपे गा य अन। तदनन्तरं पुनः गायन संहिता। तदनन्तरं प्रथमा एकवचने सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे वयं जानीमः तत्र किं भवति गायनः इति सिद्धरूपं भवति। गायनः इति सिद्धरूपं भवति। गायनः, गायनौ, गायनाः इति एतस्य सिद्धरूपं भवति। गायन, गायति इति गायनः। तर्हि गाथकः इत्यपि रूपमस्ति, गायनः इत्यपि रूपमस्ति। यदि थगन् प्रत्ययः भवति गाथकः, ण्युट् प्रत्ययः भवति चेत् गायनः इति एवं रूपद्वयं तत्र भवति। अग्रे अग्रे गच्छामः। तर्हि एषः विषयः अत्र समाप्तः। हश्च व्रीहिकालयोः इति अग्रिमं सूत्रं। हश्च व्रीहिकालयोः इति, हश्च व्रीहिकालयोः इति सूत्रमस्ति। तत्र हश्च हः च इति अस्ति। हः च इति हश्च, हश्च इत्युक्ते हः च। हश्च व्रीहिकालयोः इति, तत्र हः इति पञ्चमी एकवचनं, च इति अव्ययं, व्रीहिकालयोः इति तत्र सप्तमी द्विवचनं। व्रीहिकालयोः, व्रीहिश्च कालश्च व्रीहिकालौ तयोः इति व्रीहिकालयोः इति सप्तमी द्विवचनं। व्रीहिश्च कालश्च व्रीहिकालौ तयोः इति सप्तमी इति तत्र पूर्वसूत्राद् ण्युट् इति अनुवर्तते। पूर्वसूत्राद् ण्युट् इति अनुवर्तते। ण्युच् इति सूत्राद् ण्युट् इति अनुवर्तते। ण्युट् इति प्रत्ययविधायकं सूत्रमेतत्। ण्युट् विधायकं सूत्रमेतत्। ण्युट् इति विधीयते अत्र। तत्र पश्यामः वयं। तत्र ह इति अस्ति। ह ग्रहणेन ण्युट् इति उक्ति। ह ग्रहणेन सूत्रे हा इति अस्ति। हा इति, हः इति हा इत्यस्य पञ्चमी एकवचनं। हा इत्युक्ते द्वयोः धातोः ग्रहणमस्ति हा इत्यनेन। तत्र एवमेवमस्ति। ओहाक् त्यागे इति एकः धातुः। ओहाक् त्यागे। द्वितीय धातुः अस्ति ओहाङ् गतौ इति धातुः अस्ति। ओहाङ् गतौ इति धातु। इति धातुद्वयोः तत्र ग्रहणम् अत्र उद्दिष्टमस्ति। ओहाक्
तदेव तत्र काशिकाकारः वदति जहादि जहादिर्जिहादेश्च इति अस्ति। तत्र जहाति इत्युक्ते ओहाक् त्यागौ इति धातु। जिहाति इत्युक्ते जिहातेश्च, जिहाति इत्युक्ते जिहीते, जिहीति जिहीते अस्ति वस्तुतः। जिहीते इत्युक्ते प्राप्नोति इत्यर्थे, जिहीते इत्यर्थे भी अस्ति। तत्र जहाति अनन्तरं जिहीते पश्यामः, वयं धातुपाठं पश्यामः। ओहाङ् ओहाङ् गतौ इति धातु। एतयोः द्वयोः वस्तुतः उद्देशः अस्ति तत्र ह इत्यनेन, ह ग्रहणेन, हश्च इति ह ग्रहणेन अस्माभिः किं किं ज्ञातव्यं, तत्र एतत् ज्ञातव्यम् अस्माभिः किं किं ओहाक् त्यागे ओहाङ् गतौ इति द्वयोः तत्र ग्रहणम् अस्ति ह ग्रहणेन इति ज्ञातव्यम्। तत् ज्ञात्वा अग्रे गन्तुं शक्नुमः वयं। तत्र एवमस्ति ओहाक् इति धातु, ओहाङ् इति धातु। एताभ्यां धातुभ्यां किं भवति, ण्युट् प्रत्ययः भवति। कस्मिन् अर्थे? एकं तु व्रीहि इत्यर्थे, अनन्तरं तु काले अर्थे। एतयोः द्वयोः सम्बन्धे व्रीहि अथवा कालः, व्रीहि विषयः शब्दः भवति चेत्, कालविषयः शब्दः भवति चेत् कर्तृर्थे किं भवति, ण्युट् प्रत्ययः भवति। ओहाक् त्यागे इति धातोः अनन्तरम् ओहाङ् गतौ इति धातुः। तत्र एवमस्ति, तत्र कालार्थे भी अस्ति, अनन्तरं व्रीह्यर्थे भी अस्ति। एवं द्वयमस्ति। तत्र सिद्धान्तकौमुदीकारः किं वदति इति पश्यामः। हाकः हाङ्श्च नुट्यसाधु व्रीदु कालौ च। यथा जहाति उदकमिति हायनो व्रीहिः, जहाति भावानिति हायनो वर्षम् इति उभयत्रापि भवति। यथा वर्षार्थे भी भवति, व्रीहि इत्यर्थे भी भवति। जहाति जहाति तत्र किम् अस्ति, जहाति उदकं, जहाति उदकम् इति अस्ति। यदा तत्र एवमस्ति, यदा धान्यविशेषः अस्ति, तत्र तस्य अधिकजलस्य आवश्यकता न स्यात्, तादृशधान्यं स्यात्, तस्य विषये वदति हायनः व्रीहिः इति। यदा यदा तत्र यदा यदा कृषिकाले तस्य अधिकजलस्य आवश्यकता न स्यात्, न जानामि तस्य वस्तुतः, यः पानिं त्यजति इति, जलं त्यजति इति अस्ति। जलं त्यजति इत्युक्ते किं भवति, अधिकं जलम् उपयोगं न कुर्यात् इति स्यात्। अनन्तरं जहाति भावान् इति हायनः वर्षम् इति अस्ति। तत्र अन्यविवरणं तत्र किमपि वक्तव्यं नास्ति। अत्र मुख्यतः एतत् ज्ञातव्यं, तत्र हः च इति ग्रहणेन धातुद्वयोः ग्रहणं कर्तव्यम् इति अवगन्तव्यम् अस्माभिः। तत्र अस्ति, तत्र धातु अस्ति, किमस्ति, ओहाक् त्यागे इति अस्ति। ओहाक् पश्यतु, धातुद्वयमपि अत्र दृश्यते। तत्र हा ओहाङ् गतौ इति अनन्तरम् ओहाक् त्यागे इति। प्रथमधातुः ओहाक् त्यागे अस्ति। वयं जानीमः, रूपं तु परस्मैपदी। तत्र जहाति जहितः जहीतः इति रूपद्वयं भवति। जहति जहसि जहितः जहिता, जहामि जहिवः जहिमः इति तत्र सिद्धरूपं भवति। एतस्मात् धातोः प्रजहाति यथा कामान् सर्वान् पार्थ मनोगतान्, तत्र प्रसिद्ध भगवद्गीता श्लोकः, प्रजहाति यथा कामान् पार्थ सर्वान् पार्थ मनोगतान् इति तस्य प्रयोगः। अन्यपि प्रयोगाः सन्ति एव। तर्हि किं भवति इति पश्यामः। ओहाङ्, ओहाक् इति अस्ति चेदपि सर्वम् अनुबद्धलोपः भवति। केवलं हा इति भवति, ण्युट् भवति, यु भवति। हा यु ण्युट् प्रत्ययः, ण्युट् प्रत्ययः भवति चेत् यु इति भवति। तत्र पश्यामः, हा अनन्तरं यु इत्यस्य स्थाने युवोरनाकौ इति अन आदेशः भवति। युवोरनाकौ इति अन आदेशः। तदनन्तरं किं भवति, युवोरनाकौ इति अन आदेशः भवति चेत् पुनः युक्, आदौ युक् चुन् कृतोः इति युक् भवति। युक् भवति चेत् हा अनन्तरं य य
युक् मध्ये तत्र वयं जानीमः अनुबन्धलोपः भवति तर्हि युक् तर्हि एवं भवति हायन इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययः सुप्रत्यये अनन्तरं तत्र एवं ऋत्वं भवति चेत् अनन्तरं तत्र विसर्गः भवति हायनः इति सिद्धरूपं भवति हायनः इति सिद्धरूपं भवति एवमेवं हा धातोः किं भवति अपरत्रापि एवं भवति समानमेव भवति हायनः इति तत्र जहाति भावान् इति हायनः वर्षम् इति अपि अस्ति जहाति भावान् इति पदार्थान् त्यजति इति तत्र एवं तादृशवर्षः यदा बहुवर्षः भवति इत्यर्थे तत्र एवमस्ति अपरधातु अस्ति तदपि एकवारं धातुपरिचयं कृत्वा वयम् अग्रे गच्छामः ओहांग इति अस्ति तत्र पश्यतु सिद्धरूपम् आत्मनेपदी अस्ति जिहीते जिहाते जिहते इति अस्ति तत्र सिद्धरूपं भवति ओहांग गतौ गो इत्यर्थे जिहीते जिहाते जिहते जिहीषे जिहाथे जिहीध्वे जिहे जिहीवहे जिहीमहे इति सिद्धरूपमस्ति तस्य बुद्ध्या एव एतत् सर्वं दर्शयामि एतादृशानां धातूनां प्रयोगाणां परिचयः वीक्षितः तदेकवारं श्रवणाभ्यासः भवतु इति कृत्वा पूर्णमहं दर्शयामि तत्र पश्यामः हाक् अभवत् निट् व्रीहौ काले कर्तरि च प्रथममस्ति जहात्युतकम् इति हायनो व्रीहिः जहाति भावान् इति हायनो वर्षं जिहीते प्राप्नोति इति वा जिहीते इति अथवा प्राप्नोति इति वा इति ओहाङ् धातोः एवमेवं हायनः इति अपि रूपं भवति प्राप्नोति इति अथवा किं वदामः जिहीते इत्यर्थे गतौ इत्यर्थे गच्छति इति जिहीते इति तत्र हायनः इति रूपं एवं रूपद्वयं तत्र अस्माभिः दृष्टं तेन सह एतस्य सूत्रस्य विवरणमपि अत्र समाप्तम् अस्ति अग्रिमं सूत्रमस्ति किमस्ति पृसृल्वः समभिहारे वुन् इति अग्रिमं सूत्रं पृसृल्वः समभिहारे पुन् इति तत्र त्रिपदं सूत्रं भवति पृसृल्वः तत्र किमस्ति पृसृल्वः इति पृश्च सा च सा सृ धातु सा पृश्च सृ च पुनः किमस्ति लूश्च इति धातुत्रयं पृ धातु सृ धातु लू धातु एतेषां त्रयाणां तत्र किमस्ति इतरेतर योगद्वन्द्वः तत्र वुन् प्रत्ययः विधीयते वुन् प्रत्यय विधायकं सूत्रं वु इति दृष्ट्वा युवोरनाकौ इति स्मर्तव्यम् अस्माभिः वु इति दृश्यते अक आदेशः भवति तद्वयं जानीमः न युवोरनाकौ इति वु भवति चेत् अक यु भवति चेत् अन एतत् स्पष्टं तर्हि पृ धातु अनन्तरं सृ धातु अनन्तरं लू धातु एतेभ्यः समभिव्याहारग्रहणेन साधुकारित्वं लक्ष्यते इति उक्तं मनोरमा सिद्धान्तकौमुद्यां वदति समभिहारग्रहणेन साधुहारित्वं लक्ष्यते समभिहारः नाम किमस्ति क्रियाकौशलं समभिहारः नाम किमस्ति समभिहारेण समभिहारः इति शब्दः तत्र दत्तः अस्ति समभिहारे इत्युक्ते साधुकारित्वं लक्ष्यते साधुकारित्वं नाम किमस्ति तद् वयं समभिहारे इत्युक्ते साधुकारिता इत्युक्ते क्रियायां कुशलता
इत्यर्थः। समभिहारता नाम क्रियाकुशलता। तर्हि साधुकारित्वं तदर्थं समभिहारग्रहणेन सूत्रे समभिहारे इति शब्दग्रहणेन किम् अवगन्तव्यं? साधुकारित्वं यत्र दर्शयति तत्र अयं प्रत्ययः भवति। साधुकारित्वं नाम किमस्ति? साधुकारित्वं नाम एवमस्ति, क्रियाकुशलता। क्रियाकुशलतायां सति तत्र एवमस्ति। अन्यत्र समविहारे तत्र समविहारस्य अर्थः केवलम् अत्रैव साधुकारिता इति अस्ति। अन्यत्र सर्वत्र समविहारः इत्यस्य पौनःपुण्यतां दर्शयति। क्रियासमभिव्याहारवृत्तेः, क्रियाभ्याहारवृत्तेः इति वयं यत्र कुत्रापि दृष्टवन्तः। तत्र समभिहारः इति शब्दः सामान्यतः सूत्रेषु पौनःपुण्यं दर्शयति अथवा पुनः पुनः इति अथवा अतिशयार्थं दर्शयति। सूत्रेषु समविहार शब्दः केवलम् अस्मिन् सूत्रे साधुकारित्वं दर्शयति। तत्र तेन कारणेनैव आचार्यः तत्र विशेषेण समविहारग्रहणेन साधुकारित्वं लक्ष्यते इति उक्तवान्। अन्यथा तथा व्याख्यानस्य आवश्यकता नास्ति। कारण समविहारः इत्युक्ते अतिशयम्, अन्यथा किं पौनःपुण्यता। एतयोः द्वयोः अर्थयोः संकेतः अस्ति समविहारशब्दः। अन्यत्र सर्वत्र तस्मिन्नेव अर्थे प्रयुज्यते समविहारशब्दः। पौनःपुण्यता, पुनः पुनः अथवा अतिशयता। केवलम् अस्मिन् सूत्रे अत्र अस्मिन् सूत्रे एव तत्र एवमस्ति, समविहारशब्दस्य साधुकारित्वं लक्ष्यते इति आचार्यः उक्तवान्। साधुकारित्वं नाम क्रियाकुशलः। त्रयाणां धातूनां त्रीणि उदाहरणानि दत्तानि सन्ति। प्रवकः, सरकः, लवकः इति उदाहरणानि सन्ति। तत्र प्रवति इति प्रवकः, पृङ् धातु। तत्र पश्यामः वयं पृङ् धातु अस्ति। तत्र काशिकायामपि एवं पृ, सृ, लु इत्येतेभ्यः धातुभ्यः समविहारे वुन् प्रत्ययः भवति। वुन् प्रत्ययः धातु अस्ति पृ इति धातु। किमर्थम् एवं भवति? प्र अनन्तरम् उ वयं कुर्मः। अस्तु, पश्यामः। पृङ्गतौ इति धातु। पृङ्गतौ इति अस्ति। पृङ्गतौ इति प्रवते, प्रवेते, प्रवन्ते इति धातु रूपं प्रयोगः भवति। प्रवते, प्रवेते, प्रवन्ते, प्रवसे, प्रवेथे, प्रवध्वे। भवन्तः आहत्य गत्यर्थकधातवः एतावत् पर्यन्तं कति आगताः इति एकवारं पश्यन्तु। गतौ इत्यर्थे कति उपचत्वारिंशत् धातवः सन्ति। गत्यर्थकः धातवः उपचत्वारिंशत् धातवः सन्ति आहत्य। तर्हि पश्यतु, वयं 5-6 धातून् वयं जानीमः। अन्ये सर्वे एतादृश धातवः बहवः सन्ति। तत्र आत्मनेपदी प्रयोगः एषः। आत्मनेपदी धातु पृङ्गतौ इति ङित् अस्ति खलु, अनुदात्त ङित आत्मनेपदम्। प्रवते, प्रवेते, प्रवन्ते, प्रवसे, प्रवेथे, प्रवध्वे, प्रवे, प्रवावहे, प्रवामहे इति सिद्धरूपं भवति। पृ इति धातु। पृ धातोः तत्र पृ इति धातु प्रक्रिया सरला अस्ति। पृ इति पृ इति धातु अस्ति। पृ धातु, पृ धातोः कः प्रत्ययः? वुन् प्रत्ययः। वुन् प्रत्ययः नकारः इत्संज्ञकः। नकारः इत्संज्ञकः चेत् पृ वु इति भवति। अनन्तरं
प्रुवु इति भवति चेत् तत्र यु इति वु इत्यस्य स्थाने युवोरनाकौ इति सूत्रेण तत्र अक इति आदेशः भवति। प्रू अक इति जातं। प्रू अक इति स्थिते तत्र सार्वधातुकगुणः भवति। सार्वधातुकः गुणः भवति चेत् प्रो इति भवति। सार्वधातुकार्थधातुकयोः इति सार्वधातुकगुणः प्रो इति भवति। अक इति भवति। प्रो अक तदनन्तरं एचोयवायावः इति अवादेशे प्र व क इति प्रातिपदिकं। तस्मात् सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे प्रवक इति रूपं। प्रवक इति प्रवकः इति सिद्धरूपं भवति। प्रवकः स्पष्टमभवत् इति मन्ये। तत्र विषयः अपरधातुः किमस्ति? अपरधातुः अस्ति सृ धातुः अस्ति खलु। सृ धातुः अस्ति। सृ धातोः अपि एवमेवं भवति। यु अनन्तरं यु इत्यस्य वुन् इति युवोरनागौ इति वु बुत्यस्थाने अक इति भवति। सृ अक इति भवति। सृगतौ इति धातु। तस्मात् वुन् प्रत्ययः तस्य अक आदेशः सृ अक। सृ इति धातु सृ इति धातु कथं भवति इति पश्यामः। सृ धातु सृगतौ इति धातु अस्ति। सरति रूपं तु भवन्तः जानन्ति कदाचित्। सरति इति प्रयोगः। सरति सरतः सरन्ति। सरसि सरथः सरथ सरामि सरावः सरामः इति सृ धातु सृगतौ इति। तस्य अर्थभेदेन सकर्मकः अकर्मकश्च दृश्यते इति उक्तं। वेगेन गच्छति अस्मिन् अर्थे यदि अयं धातुः प्रयुज्यते तर्हि सार्वधातुकलकारेषु अस्य धाव इति आदेशः भवति। वेगेन गच्छति इति अर्थे प्रयुज्यते चेत् धावति इति भवति। अस्य धावति इति आदेशः भवति। तानि रूपाणि अपि अत्र निर्दिष्टानि सन्ति। धावति धावतः धावन्ति धावसि धावतः धावति। भवन्तः जानन्ति। अस्तु तर्हि इति सरति इति प्रयोगः। पश्यतु। पूर्वोद्दिष्टाम् उपसरपुरीं श्रीविशालां विशालाम् इति कालिदासः मेघदूते। तेनोदीचीं दिशु मनुसरे स्थिर्यगायामशोभि इत्यपि मेघदूते अस्ति। अग्रे सृ धातु अक आदेशः तत्र गुणः भवति। गुणः भवति चेत् सृ धातोः तत्र गुणः भवति चेत् सर् इति भवति। सार्वधातुकगुणः सार्वधातुकगुणः भवति चेत् सर् इति भवति। सर् अक सर् अक सर् अक संहिता सरक इति भवति। सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे सरकः इति सिद्धरूपं भवति। तदनन्तरं पुनः अग्रिमधातुः अस्ति लू इति धातुः अस्ति। लू धातु वयम् इतः पूर्वं दृष्टवन्तः। लुनाति इति लवकः। तर्हि अत्र सरकः इति साधु सरति इति सरकः। साधु प्रवति इति प्रवकः। एतेषां शब्दानाम् अर्थः अयमस्ति। कर्तृर्थे अस्ति खलु। साधु प्रवति इति प्रवकः। साधु सरति इति सरकः। साधु लुनाति इति लवकः। सम्यक् कर्तनं करोति। लुनाति लुनाति पूर्वं दृष्टवन्तः वयं लून्यलवने। तेन कारणेन कर्तने इति वयम् इदानीं तस्य क्रिया तस्य आवश्यकता। लून्य धातु लून्यछेदने इति धातु अस्ति। लून्यछेदने इति धातु पूर्वं दृष्टवन्तः। तेन कारणेन इदानीम् अहम् इदानीं न तद् न दर्शयामि। लू अक इति भवति। लू अक इति भवति चेत् तत्र सार्वधातुकगुणः लो अक इति भवति। सार्वधातुकार्थधातुकयोः। तदनन्तरं एचो यवायावः इति अवादेशे एवं भवति। लवक इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययस्य पुनः ऋत्वे विसर्गे लवक इति लवकः इति रूपत्रयम् आहत्य।
प्रवकः सरकः लवकः इति रूपत्रयम्। साधु प्रवतीति साधु प्रवतीति प्रवकः, साधु सरतीति सरकः, साधु लवतीति लवकः इति एवं रूपत्रयं भवति। आशिषि च इत्यपि उक्तम्। आशिषि च आशीर्विषयार्थवृत्तेः वुन् स्यात् कर्तरि। तत्र यत्र तत्र एवमस्ति आशीर् आशिषि च इति सूत्रमस्ति, द्विपदं सूत्रमस्ति। आशिषि च इति द्विपदं सूत्रम्। आशिषि च इति आशिषि इति सप्तमी एकवचनम्। यदा यत्र आशीर्वादार्थः आशीर्लिङ्ग् इति वयं जानीमः न, आशीर्लिङ्ग् इत्यस्य अर्थः भवति आशीर्वादार्थः भवति यत्र, तस्मिन् अर्थे आशिषि गम्यमानायां धातुमात्रात् वुन् प्रत्ययः भवति। यदा आशिषि गम्यमानायाम् इति अस्ति, आशिषि गम्यमानायाम् इत्युक्ते कः अर्थः? आशीर्वादे विषये, यत्र आशीर्वादः विषयः भवति। यदा यदा वयं किं वदामः आशीर्वादविषयः इत्युक्ते नन्ददात्, यदा वयं जानीमः न, यदा भवतु भवतात् भवतां भवन्तु इति भवतात् नन्ददात् इत्यादि इत्यादि प्रयोगः भवति। तत्र जीवतात् इत्यादि प्रयोगः आशीर्लिङ्ग् इति आशीर् अर्थे तत्र भवति। तस्मिन् अर्थे अपि आशीर्वादार्थे अपि धातुभ्यः कर्तृर्थे वुन् प्रत्ययः भवति। वुन् प्रत्ययः भवति। यदा यदा नन्ददात् जीवतात् इति जीवकः, यदा यदु बहुकालं जीवताम् इति बहुकालं एषः जीवतु जीवतात् इत्यर्थे जीवकः इति आशीर्वादार्थे जीवकः जीवः जीवकः इति प्रयोगः भवति। एवं द्वित्रि उदाहरणानि तत्र दत्तानि सन्ति। जीवतात् इति जीवकः अर्थात् नन्ददात् इति नन्दकः, नन्ददात् इति नन्दकः। जीव इति एकः धातुः अस्ति, जीव धातुः अस्ति। पश्यतु, जीव प्राणधारणे इति धातुः अस्ति। जीव प्राणधारणे, जीव प्राणधारणे इति धातोः एषः शब्दः निष्पन्नः भवति। जीव प्राणधारणे इति अस्ति। जीवति जीवतः जीवन्ति, जीवसि जीवतः जीवता इति जीवधातु। जीवधातोः अर्थः अस्ति प्राणधारणे इत्यर्थः। तदेव न जीवति इति वयं वदामः। भ्वादिगणः परस्मैपदी अकर्मकधातु सेट् धातु भवति जीवति इति। तस्मात् धातोः तत्र किं भवति? जीव, जीव इति धातु, जीव जीव धातोः अपि जीवतात् इति जीवकः। कः प्रत्ययः? वुन् प्रत्ययः भवति इत्यर्थे। आशीर्वादार्थे इत्युक्ते यदा किं वदामः, एकं तु आशिषि लिङ् लोटौ इति अस्ति खलु, आशिषि लिङ् लोटौ इति सूत्रमस्ति। आशीरर्थे के धातवः? एकं तु आशीर्लिङ् इति धातु, अनन्तरं लोट् लकारः। एतौ द्वौ अपि यदा यदा लकारः भवति जियात् इति भवति, अथवा जीवतात् इति भवति। जीवतु जीवतात् इति। एकं तु जियात्, आशीर्लिङ्गि जियात् इति रूपं भवति। लोट् लकारे भवत् जीयतात् जीवतात् इति रूपं भवति, जीवतात् इति रूपं भवति। तर्हि एतस्मिन् अर्थे जीवकः इति प्रयोगः। जीवकः जीवधातु वुन् प्रत्ययः। वुन् प्रत्ययस्य पुनः किं भवति? जीव वुन् प्रत्ययस्य अक। समान प्रक्रिया विशेषतया तत्र नास्ति। जीवक, तस्मात् सुप्रत्यये रुत्वे विसर्गे जीवकः इति रूपं भवति। जीवकः इति। इतोपि एकं रूपम् आचार्यः तत्र सूचितवान् अस्ति, नन्ददात् इति नन्दकः। नन्दधातु वयं जानीमः, नन्दयति इति नन्दनः इति वयं नन्दिग्रहिपचादिभ्यो लुनिन्यचः इति सूत्रसन्दर्भे वयं दृष्टवन्तः। तेन कारणेन तद् विशेषतया वक्तव्यं नास्ति। धातुः अस्ति, नन्दधातुः अस्ति।
नन्त धातु तस्मात् अक नन्तक नन्तकः पुण्यप्रत्ययः पुण्यप्रत्ययस्य अक आदेशः नन्द अक नन्दक इति भवति नन्तक इति भवति आशीः आशीर्वादः कस्य धर्मः अस्ति यः प्रयोक्ता भवति तस्य धर्मः अस्ति स एव आशीर्वादं प्रयोक्तः धर्मः अस्ति खलु यदा आशीर्वादः करं करोति यः प्रयोक्ता भवति आशीर्वादः प्रयोक्तुः धर्मः अस्ति आशासितुः पित्रादेः इयम् उक्तिः इति अपि अस्ति तद् कथमस्ति जीवकः नन्तकः इत्यादिकं कदा अस्ति आशासितुः पित्रातेः इयम् उक्तिः यः कोऽपि वा तत्र द्वयोः भेदः अस्ति आशीः इति प्रयोक्तुः धर्मः कथं यदा कोऽपि प्रणामं करोति कस्यचित् समीपं गत्वा ज्येष्ठानां समीपं गत्वा तत्र किं करोति प्रणामादिकं करोति प्रणामादिकं करोति चेत् पित्रादेः इयम् उक्तिः किं जीवको भव अथवा नन्तको भव इत्यादि इत्यादि प्रयोगः एतत् कस्य उक्तिः अस्ति पित्रादीनाम् उक्तिः अस्ति यस्य पुरतः प्रणामादिकं करोति तस्य धर्मः एषः तदेव उक्तम् आशीः प्रयोक्तुः धर्मः यः आशीर्वादः यः आशीर्वादं ददाति तस्य धर्मः अस्ति तर्हि सः अर्थात् आशीर्वादं यः ददाति सः एतस्य शब्दस्य प्रयोगं करोति इत्यर्थः सः एतस्य शब्दस्य प्रयोगं करोति इत्यर्थः तर्हि जीवकः नन्तकः इत्यादिकं प्रयोक्ता तस्य धर्मः अस्ति एवं तत् ज्ञातव्यं तावदेव अस्ति तत्र एतेन एतस्य विवरणं समाप्तम् आशिषि च इदानीं वयम् अत्र अस्माकम् एक सोपानमस्ति वयं तृतीयाध्यायस्य वस्तुतः प्रथमपादे वयं स्मः अष्टाध्याय्याः प्रथमपादे वयं स्मः अस्माकम् आरम्भं वयं भवन्तः एकवारं स्मरन्ति चेत् योग्यं यदा वयं तृतीयाध्यायस्य प्रथमपादस्य 91 आरम्भसूत्रं किमस्ति धातोः इति सूत्रं धातो तर्हि मम कथनस्य आशयः एतावत्पर्यन्तं वयम् इदानीम् ऊनषष्ठि अर्थात् 69 सूत्राणाम् अध्ययनम् अस्माकम् अभवत् मध्ये बहवः श्रान्ताः अपि जाताः इति अहं सङ्ख्यातः अवगन्तुं शक्नोमि परन्तु ये भवतां मसिल् पवर् अधिकमस्ति ते अग्रे गच्छन्ति येषां मसिल् पवर् न्यूनं भवति ते मध्ये मध्ये ड्राप् भवन्ति अस्तु नाम अग्रे गच्छामः इदानीं तृतीय अध्यायस्य द्वितीयपादस्य प्रथमं सूत्रमस्ति एतत् कर्मण्यन् इति सूत्रमस्ति कर्मणि अण् इति एतत् बहु प्रसिद्धं सूत्रमस्ति अनन्तरम् एतस्य बहु रूपाणि भवन्ति एतत् किञ्चित् विशिष्टं सूत्रमस्ति कर्मण्यन् इति सूत्रम् तत्र एवमस्ति कर्मणि उपपदे धातोः अण् प्रत्ययः स्यात् अण् प्रत्यय विधायकं सूत्रमस्ति कर्मणि अण् इति द्विपदं सूत्रं कर्मणि अण् इति अस्ति पश्यामः सूत्रं पश्यामः एकवारं तत्र कर्मणि अण् कर्मणि इति सप्तमी एकवचनम् अण् इति प्रथम एकवचनं कृत् इति पूर्ववत् अनुवर्तते अत्र प्रत्ययः परश्च आद्युदात्तश्च धातोः इति सर्वे यथा पूर्वम् अधिकाराः तत्र एवमस्ति कर्मणि यदा भवति कर्मणि यदा कर्म इति विषये तत्र एवं भवति कर्म त्रिविधं भवति निर्वर्त्यं कर्म भवति विकार्यं कर्म भवति प्राप्य कर्म इति तत्र केचन एवं
क्रिया एवं एवं एतस्य भेदः अस्ति। त्रिविधं कर्म निर्वृत्यं विकार्यं प्राप्यं च सर्वत्र कर्मणि उपपदे धातोः अण् प्रत्ययः भवति इति अस्ति। तत्र एतद् भवन्तः कदाचित् जानन्ति एवं कर्मणः त्रैविध्यं जानन्ति इति मन्ये। यदि न जानन्ति चेदपि वदामि। तत्र कर्मणि एवं भवति यदा यदा निर्वर्त्यकर्म इति भवति। निर्वर्त्यकर्म इत्युक्ते यस्य कस्यापि तत्र निवर्तनं करोति। तत्र यदा उदाहरणं भवति निर्वर्त्यकर्ममिति तत्र यदा कुम्भं करोति इति कुम्भकारः, कुम्भं करोति इति कुम्भकारः, कुम्भकारः इति तत्र यदा कुम्भनिर्माणं करोति तर्हि तत्र निर्वर्तयति सः, तस्य निर्माणं करोति। तेन तत्र नगरकारः नगरस्य निर्माणं करोति, नगरं करोति इति नगरकारः। अन्यत् किं भवति, अन्यत् विकार्यं भवति, तद् यदि पूर्वम् अस्ति तस्य किञ्चित् परिवर्तनं करोति इति। तत्र तद् उदाहरणानि वयम् अग्रे एकैकं वयं पश्यामः। तत्र विकार्यमिति काण्डलावः शरलावः किञ्चित् भिन्नं तत्र अस्ति। परन्तु यदा यदा विकार्यं करोति, यदा यदा सुवर्णस्य कुण्डलनिर्माणं करोति इत्यादिकं भवति, तत्र किं भवति, तत्र विकार्यं भवति, तस्य दुग्धं दधि इत्यादिकं भवति खलु, दुग्धदधि करोति इति। प्राप्यमिति तत्र यत्र वेदाध्यायः इति यदा प्राप्यकर्म इत्युक्ते ग्रामं गच्छति, यदा आदित्य ग्रामं गच्छति इत्यादि उदाहरणानि। तत्र एकस्मात् अपरस्थानं प्रति प्राप्नोति इति प्राप्यम् इति भवति। तत्र प्राप्नोति इति यदा ग्रामं गच्छति इत्यादि उदाहरणानि तत्र भवन्ति। तत्र तादृश उदाहरणानि सन्ति। तर्हि कर्मणः त्रैविध्यमस्ति, निर्वर्त्यकर्म, विकार्यकर्म, प्राप्यकर्म इति। सन्दर्भानुसारं वयं पश्यामः तत्। अनन्तरं तर्हि तेषु सर्वेषु अपि सर्वत्र कर्मणि उपपदे धातोः अण् प्रत्ययः भवति। कर्म यदि उपपदं भवति, कर्म उपपदं भवति चेत् धातोः किं भवति, अण् प्रत्ययः भवति इति उत्सर्गः नियमः। सर्वेभ्यः धातुभ्यः अयं नियमः अस्ति, अण् प्रत्ययः भवति इति अस्ति। तत्र उदाहरणेन वयं तदितोपि स्पष्टं वयं पश्यामः। तत्र कौमुद्याम् एकवारं पश्यामः। कर्मणि उपपदे धातोः अण् प्रत्ययः स्यात्, अत्र उपपदसमासः भवति। अत्र उपपदसमासः भवति, अर्थात् तत्र उपपदं भवति खलु कर्म, तर्हि उपपदसमासः भवति। तदा प्रक्रिया किञ्चित् दीर्घा भवति। प्रक्रियां पश्यामः। प्रक्रियातः वयम् इतोपि अवगन्तुं शक्नुमः। तत्र कुम्भं करोति इति कुम्भकारः इति प्रथमम् उदाहरणं तत्र दत्तमस्ति। कुम्भं करोति इति कुम्भकारः। तत्र कथं भवति, कुम्भम् इति कर्म, कुम्भं करोति इति अस्ति खलु, कुम्भं करोति इति। कुम्भं करोति, अहम् एकवारं लिखित्वा दर्शयामि। कुम्भं करोति इति अस्ति। तत्र एवं तस्य लौकिकविग्रहः कुम्भकारः इत्यस्य लौकिकविग्रहः कुम्भं करोति इति लौकिकविग्रहः। तत्र अलौकिकविग्रहः कथं भवति इत्युक्ते तत्र पश्यतु, कुम्भ इति भवति, अनन्तरम् अम् इति भवति। इति अलौकिकः विग्रहः, अलौकिकः विग्रहः भवति। कुम्भ अम् इति अस्ति। तदनन्तरं किं भवति, कृ इति भवति। अनन्तरम् अनेन सूत्रेण अण् प्रत्ययः भवति। अनेन सूत्रेण अण् प्रत्ययः अस्ति। अण् प्रत्ययः भवति चेत् किं भवति, कुम्भ अम् कृ अण् कृ अण् इति भवति। एवम् एतस्य विग्रहवाक्यं भवति। एवम् एतस्य एवं भवति। कुम्भ इति कुम्भ अम्, कुम्भ अम् इति कर्म इति दर्शयितुं, कारणं द्वितीय एकवचनस्य प्रत्ययः अम्, द्वितीय एकवचनस्य प्रत्ययः अम्, कुम्भ अम् इति अस्ति, इत्युक्ते कर्म अस्ति इति दर्शयति। तत्र कुम्भ अम् कृ अण् इति भवति। कुम्भ अम् कृ इति तत्र एवं भवति। तत्र उपपदं अण् नास्ति वस्तुतः। इदानीं
अनन्तरं भवति वस्तुतः कुम्भ अङ्कृ इत्येव तिष्ठति तत्र तत्र उपपदं सप्तमीस्थम् इति सूत्रमस्ति तत्र उपपदं सप्तमीस्थम् इति सूत्रेण तत्र तत्र किं भवति कर्मण्यण तत्र समासः भवति चेत् किं भवति कुम्भ इति भवति कृ इति भवति अम् इत्यस्य सुबो धातु प्रातिपदिकयोः इति लोपः भवति कृ अनन्तरं न इति भवति एवं कुम्भ कृ ण इति कुम्भ कृ अण इति भवति कुम्भ कृ अण इति अण इत्युक्ते अण प्रत्ययः अण प्रत्ययस्य किं भवति नकारस्य संज्ञालोपः तर्हि तत्र किं भवति अण इत्यस्य लोपः भवति तर्हि इत्येव अवशिष्येत तत्र इति अवशिष्येत तर्हि कुम्भ इदानीं किं जातं कुम्भ कृ इति भवति वयं जानीमः अचोनिनिति इति सूत्रमस्ति अचोनिनिति इति सूत्रेण तत्र उपपदं सप्तमीस्थम् इति सूत्रेण तत्र उपपदसंज्ञा अभवत् तस्य उपपदसंज्ञा अभवत् तर्हि कुम्भ उपपदसंज्ञा कुम्भ कृ अभवत् इदानीं किं भवति अचोनिनिति इति सूत्रेण तत्र वृद्धि भवति चेत् किम् अस्ति कुम्भ आर इति भवति न आर आर्य इति भवति क्षम्यताम् एकवर्णः गतः एवं भवति ऋकारस्य स्थाने वृद्धि तर्हि कुम्भ क आर् अण् प्रत्ययः तर्हि पुनः किं भवति एतत् मिलित्वा किं भवति कुम्भ अनन्तरं किं भवति कार इति भवति एवम् अस्ति कुम्भकार इति भवति कुम्भकार इति अस्ति कार इति कृदन्त शब्दः तेन सह योगे तत्र किं भवति तत्र षष्ठी विभक्ति भवति तत्र अर्थात् षष्ठी कर्तृकर्मणोः कृति इति अस्ति कुम्भकार इति भवति चेत् कर्तृकर्मणोः कृति कुम्भस्य कारः कुम्भकारः इति भवति खलु यदा पूर्वं तु कुम्भं करोति इति कुम्भकारः परन्तु प्रक्रिया मध्ये किं भवति यदा यदा कृदन्तप्रत्ययेन सह योगः भवति तत्र कर्तृकर्मणोः कृति इति तत्र किं भवति षष्ठी विभक्ति भवति तद् एक विशिष्टं कार्यं तत्र ज्ञातव्यं तत्र केन एतस्य विग्रहवाक्यम् एवं भवति कुम्भस्य इति भवति कुम्भस्य एवं भवति कुम्भस्य कार इति यदा तत्र षष्ठी भवति कर्तृकर्मणोः कृति इति सूत्रेण तत्र षष्ठी विभक्ति भवति तत्र षष्ठी विभक्ति भवति चेत् इदानीं समासः करणीयः भवति अत्र कुम्भस्य कारः इति अस्ति कुम्भस्य कारः इति भवति चेत् तस्य अलौकिकविग्रहः कथं भवति कुम्भ अनन्तरं कः प्रत्ययः भवति तत्र ङस् प्रत्ययः भवति ङस् प्रत्ययः भवति एवं भवति कुम्भस्य कुम्भ ङस् कार इति भवति किमर्थम् इति कुम्भ ङस् कार इति भवति चेत् तत्र उपपदमतिङ् इति सूत्रेण तत्र समासः भवति अत्र उपपदमतिङ् कुम्भशब्दस्य उपपदत्वमस्ति तद् वयं पूर्वं दृष्टवन्तः तत्र उपपदं सप्तमीस्थम् इति सूत्रम् अत्र अस्ति इदानीं कुम्भस्य कारः इदानीम् उपपदमतिङ् इति सूत्रेण तत्र पुनः समासः भवति समासः भवति चेत् सुबो धातु प्रातिपदिकयोः इति सूत्रेण तस्य किं भवति तत्र ङस् इत्यस्य लोपः भवति तर्हि कुम्भकार इति भवति तस्मात् सुप्रत्यये ऋत्वे विसर्गे कुम्भकारः
एवं भवति कुम्भकारः इति रूपं भवति तत्र किञ्चित् दीर्घमस्ति तत्र कुम्भ कुम्भं करोति इति अस्ति खलु कुम्भं करोति इति अस्ति कुम्भं करोति कुम्भ अमकृ कुम्भकृ अ तदनन्तरं पुनः तत्र वृद्धि कुम्भकार कुम्भकार कुम्भस्य कारः तदनन्तरं पुनः समासः तत्र समासः भूत्वा तत्र कुम्भकारः इति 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 रूपं भवति कुम्भकारः इति कुम्भं करोति इति कुम्भकारः तर्हि एवमपि प्रश्नः अस्ति यदा कोऽपि पृच्छति आदित्यं पश्यति इति अस्ति आदित्यं पश्यति इति तत्र भवति वा तत्र दृशु धातुः अस्ति तर्हि कुम्भं करोति इति कुम्भकारः तर्हि आदित्यं पश्यति इत्यत्र तत्र किं भवति तत्र तथा अण्प्रत्ययः भवति वा तस्मात् अण्प्रत्ययः भूत्वा रूपं भवति वा इति प्रश्नः सर्वधातुभ्यः भवति इति उक्तं भवद्भिः तर्हि कथं भवति इति प्रश्नः तर्हि तत्र उत्तरमस्ति आचार्यः उक्तवान् आदित्यं पश्यति इत्यादौ अनभिधानात् न अनभिधानात् न किमर्थम् अनभिधानात् इति पूर्वाचार्याणां तादृशव्यवहारः नास्ति इत्यर्थः तादृशव्यवहारः पूर्वाचार्याणां नास्ति इति कृत्वा तथा प्रयोगः नास्ति इति तदेव आदित्यं पश्यति इत्यादौ अनभिधानात् अनभिधानात् न न इत्युक्ते अण्प्रत्ययः दृशधातोः अण्प्रत्ययः न भवति अन्यथा आदित्यं दर्शः इति रूपमस्ति वा आदित्यदर्शः इति रूपमस्ति वा तथा नास्ति आदित्यदर्शः इति रूपं नास्ति यथा कुम्भकारः इव आदित्यदर्शः इति रूपं न भवति किमर्थं न भवति इत्युक्ते तथा प्रयोगः नास्ति पूर्वाचार्याणां तादृशप्रयोगः कुत्रापि न दृष्टः तेन कारणेन तथा प्रयोगः न इति अवगन्तव्यम् इति आशयः अग्रिमविषये वार्तिकमस्ति तद् वयम् इदानीं सोमवासरे वयं पश्यामः त्रेण अद्यतनस्वर्गस्य समाप्तिं कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्ति